अथ 15 सर्गः। मेधावी तु ततो ध्यात्वा स किञ्चिदिदमुत्तरम् लब्धसंज्ञस्ततस्तम् तु वेदज्ञो नृपमब्रवीत्। इष्टिम् तेऽहम् करिष्यामि पुत्रीयाम् पुत्रकारणात् अथर्वशिरसि प्रोक्तैर्मन्त्रैः सिद्धाम् विधानतः। ततः प्राक्रमदिष्टिम् ताम् पुत्रीयाम् पुत्रकारणात् जुहावाग्नौ च तेजस्वी मन्त्रदृष्टेन कर्मणा। ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः भागप्रतिग्रहार्थम् वै समवेता यथाविधि। ताः समेत्य यथा न्यायम् तस्मिन् सदसि देवताः अब्रुवन् लोककर्तारम् ब्रह्माणम् वचनम् ततः। भगवंस्त्वत्प्रसादेन रावणो नाम राक्षसः सर्वान्नो बाधते वीर्याच्छासितुम् तन्न शक्नुमः। त्वया तस्मै वरो दत्तः प्रीतेन भगवंस्तदा मानयन्तश्च तम् नित्यम् सर्वम् तस्य क्षमामहे। उद्वेजयति लोकान् स्त्रीनुच्छ्रितान् द्वेष्टि दुर्मतिः शक्रम् 13 राजानम् प्रदर्शयितुमिच्छति। ऋषीन् यक्षान् स गन्धर्वान् ब्राह्मणानसुरांस्तथा अतिक्रामति दुर्धर्षो वरदानेन मोहितः। नैनम् सूर्यः प्रतपति पार्श्वे वाति न मारुतः चलोर्मिमालीतम् दृष्ट्वा समुद्रोऽपि न कम्पते। तन्महन्नो भयम् तस्माद्राक्षसाद्घोरदर्शनात् वधार्थम् तस्य भगवन्नुपायम् कर्तुमर्हसि। एवमुक्तः सुरैः सर्वैश्चिन्तयित्वा ततोऽब्रवीत् हन्तायम् विदितस्तस्य वधोपायो दुरात्मनः। तेन गन्धर्वयक्षाणाम् देवतानाम् च रक्षसाम् अवध्योऽस्मीति वागुक्ता तथेत्युक्तम् च तन्मया। नाकीर्तयदवज्ञानात् तद्रक्षो मानुषांस्तदा तस्मात् समानुषाद्वध्यो मृत्युर्नान्योऽस्य विद्यते। एतच्छ्रुत्वा प्रियम् वाक्यम् ब्रह्मणा समुदाहृतम् देवा महर्षयः सर्वे प्रहृष्टास्ते भवंस्तदा। एतस्मिन्नन्तरे विष्णुरुपयातो महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः। वैनतेयम् समारुह्य भास्करस्तो यदम् यथा तप्तहाटककेयूरो वन्द्यमानः सुरोत्तमैः। ब्रह्मणा च समागत्य तत्र तस्थौ समाहितः तमब्रुवन् सुराः सर्वे समभिष्टूय सन्नताः। त्वाम् नियोक्ष्यामहे विष्णो लोकानाम् हितकाम्यया। राज्ञो दशरथस्य त्वमयोध्याधिपतेर्विभो धर्मज्ञस्य वदान्यस्य महर्षि समतेजसः। अस्य भार्यासु तिसृषु श्रीकीर्त्युपमासु च विष्णो पुत्रत्वमागच्छ कृत्वात्मानम् चतुर्विधम्। तत्र त्वम् मानुषो भूत्वा प्रवृद्धम् लोककण्टकम् अवध्यम् दैवतैर्विष्णो समरे जहि रावणम्। स हि देवान् स गन्धर्वान् सिद्धांश्च ऋषिसत्तमान्। राक्षसो रावणो मूर्खो वीर्योद्रेकेण बाधते। ऋषयश्च ततस्तेन गन्धर्वाप्सरसस्तथा क्रीडन्तो नन्दनवने रौद्रेण विनिपातिताः। वधार्थम् वयमायातास्तस्य वै मुनिभिः सह सिद्धगन्धर्वयक्षाश्च ततस्त्वाम् शरणम् गताः। त्वम् गतिः परमादेव सर्वेषाम् नः परम् तप वधाय देव शत्रूणाम् नृणाम् लोके मनः कुरु। एवम् स्तुतस्तु देवेशो विष्णुस्त्रिदश पुङ्गवः पितामहपुरोगांस्तान् सर्वलोकनमस्कृतः। अब्रवीत् 13 सर्वान् समेतान् धर्मसंहितान्। भयम् त्यजत भद्रम् वो हितार्थम् युधि रावणम्। सपुत्रपौत्रम् सामात्यम् समन्त्रिज्ञातिबान्धवम् हत्वा क्रूरम् दुराधर्षम् देवर्षीणाम् भयावहम्। 10 वर्षसहस्राणि 10 वर्षशतानि च वत्स्यामि मानुषे लोके पालयन् पृथिवीमिमाम्।
एवम् दत्त्वा वरम् देवो देवानाम् विष्णुरात्मवान् मानुष्ये चिन्तयामास जन्मभूमिमथात्मनः ततः पद्मपलाशाक्षः कृत्वात्मानम् चतुर्विधम् पितरम् रोचयामास तदा दशरथम् नृपम् ततो देवर्षि गन्धर्वाः सरुद्राः साप्सरो गणाः स्तुतिभिर्दिव्यरूपाभिस्तुष्टुवर्मधुसूदनम् तमुद्धतम् रावणमुग्रतेजसम् प्रवृद्धदर्पम् त्रिदशेश्वरद्विषम् विरावणम् साधु तपस्वि कण्टकम् तपस्विनामुद्धरतम् भयावहम् तमेव हत्वा सबलम् सबान्धवम् विरावणम् रावणमुग्रपौरुषम् स्वर्लोकमागच्छ गतज्वरश्चिरम् सुरेन्द्रगुप्तम् गतदोषकल्मषम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 15 सर्गः। अथ 16 सर्गः। ततो नारायणो विष्णुर्नियुक्तः सुरसत्तमैः जानन्नपि सुरानेवम् श्लक्ष्णम् वचनमब्रवीत् उपायः को वधेतस्य राक्षसाधिपतेः सुराः यमहन्तम् समास्थाय निहन्यामृषिकण्टकम् एवमुक्ताः सुराः सर्वे प्रत्यूचुर्विष्णुमव्ययम् मानुषम् रूपमास्थाय रावणम् जहि संयुगे सहितेऽपे तपस्तीव्रम् दीर्घकालमरिन्दमः येन तुष्टो भवद्ब्रह्मा लोककृल्लोकपूर्वजः सन्तुष्टः प्रददौ तस्मै राक्षसाय वरम् प्रभुः नानाविधेभ्यो भूतेभ्यो भयम् नान्यत्र मानुषात् अवज्ञाताः पुरा तेन वरदाने हि मानवाः एवम् पितामहात् तस्माद्वरदानेन गर्वितः उत्सादयति लोकाम् स्त्रीन् स्त्रियश्चाप्युपकर्षति तस्मात् तस्य वधो दृष्टो मानुषेभ्यः परम् तप इत्येतद्वचनम् श्रुत्वा सुराणाम् विष्णुरात्मवान् पितरम् रोचयामास तदा दशरथम् नृपम् स चाप्यपुत्रो नृपतिस्तस्मिन् काले महाद्युतिः अजयत्पुत्र्यामिष्टिम् पुत्रेऽप्सुररिसूदनः स कृत्वा निश्चयम् विष्णुरामन्त्र्य च पितामहम् अन्तर्धानम् गतो देवैः पूज्यमानो महर्षिभिः ततो वै यजमानस्य पावकादतुलप्रभम् प्रादुर्भूतम् महद्भूतम् महावीर्यम् महाबलम् कृष्णम् रक्ताम्बरधरम् रक्तास्यम् दुन्दुभिस्वनम् स्निग्धहर्यक्षतनुजश्मश्रुप्रवरमूर्धजम् शुभलक्षणसम्पन्नम् दिव्याभरणभूषितम् शैलशृङ्गसमुत्सेधम् दृप्तशार्दूलविक्रमम् दिवाकरसमाकारम् दीप्तानलशिखोपमम् तप्तजाम्बूनदमयीम् राजतान्तपरिच्छदाम् दिव्यपायससम्पूर्णाम् पात्रीम् पत्नीमिव प्रियाम् प्रगृह्य विपुलाम् दोर्भ्याम् स्वयम् मायामयीमिव समवेक्ष्याब्रवीद्वाक्यमिदम् दशरथम् नृपम् प्राजापत्यम् नरम् विद्धि मामिहाभ्यागतम् नृप ततः परम् तदा राजा प्रत्युवाच कृताञ्जलिः भगवन् स्वागतम् तेऽस्तु किमहम् करवाणि ते अथो पुनरिदम् वाक्यम् प्राजापत्यो नरोऽब्रवीत् राजन्नर्चयता देवानद्य प्राप्तमिदम् त्वया इदम् तु नृपशार्दूलपायसम् देवनिर्मितम् प्रजाकरम् गृहाणत्वम् धन्यमारोग्यवर्धनम् भार्याणामनुरूपाणामश्नीतेति प्रयच्छ वै तासु त्वम् लप्स्यसे पुत्रान् यदर्थम् यजसे नृप तथेति नृपतिः प्रीतः शिरसा प्रतिगृह्यताम् पात्रीम् देवान्न सम्पूर्णाम् देवदत्ताम् हिरण्मयीम् अभिवाद्य च तद्भूतमद्भुतम् प्रियदर्शनम् मुदा परमया युक्तश्चकाराभिप्रदक्षिणम् ततो दशरथः प्राप्य पायसम् देवनिर्मितम् बभूव परमप्रीतः प्राप्य वित्तमिवाधनः ततस्तदद्भुतप्रख्यम् भूतम् परमभास्वरम्
संवर्तयित्वा तत्कर्म तत्रैवान्तरधीयत हर्षरश्मिभिरुद्योतम् तस्यान्तःपुरमाबभौ शारदस्याभिरामस्य चन्द्रस्येव नभोंशुभिः सोऽन्तःपुरम् प्रविश्यैव कौसल्यामिदमब्रवीत् पायसम् प्रतिगृह्णीष्व पुत्रीयम् त्विदमात्मनः कौसल्यायै नरपतिः पायसार्धम् ददौ तदा अर्धादर्धम् ददौ चापि सुमित्रायै नराधिपः कैकेय्यै चावशिष्टार्धम् ददौ पुत्रार्थकारणात् प्रददौ चावशिष्टार्धम् पायसस्यामृतोपमम् अनुचिन्त्य सुमित्रायै पुनरेव महामतिः एवम् तासाम् ददौ राजा भार्याणाम् पायसम् पृथक् ताश्चैवम् पायसम् प्राप्य नरेन्द्रस्योत्तमस्त्रियः सम्मानम् मेनिरे सर्वाः प्रहर्षोदितचेतसः ततस्तु ताः प्राश्यतमुत्तमस्त्रियो महीपतेरुत्तमपायसम् पृथक् हुताशनादित्यसमानतेजसोचिरेण गर्भान् प्रतिपेदिरे तदा ततस्तु राजा प्रतिवीक्ष्यता स्त्रियः प्ररूढगर्भाः प्रतिलब्धमानसः बभूव हृष्टस्त्रिदिवे यथा हरिः सुरेन्द्रसिद्धर्षिगणाभिपूजितः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 16 सर्गः।